अस्तु, सर्वे सिद्धाः? प्रारभामहे। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। नमो नमः। सुप्रभातम्। अनुवाद लेखन कार्यशालायाः अस्मिन् चतुर्थे दिवसे प्रथमे सत्रे सर्वेषां हार्दं स्वागतम्। उत्साहः वर्तते वा न वा? सर्वे उत्सुकः अधिकं किमपि ज्ञातुं? सत्यम्, एकवारम् आम् इति वक्तव्यम् उच्चैः। सत्यं। अस्तु, तर्हि मया सत्रमेकं यः स्वीकृतं तदा शब्द व्यापार विषये अस्माभिः चर्चा कृता। शब्दानां चयने काः समस्याः अस्माभिः अनुभूयन्ते, तत्र शब्दकोशस्य उपयोगं, शब्दकोशः साधनरूपं कथं भवितुम् अर्हति, तत्पूर्वमपि शब्दकोशः कथं द्रष्टव्यः ननु इत्यस्य चर्चा अस्माभिः कृता। सत्रेऽस्मिन् अग्रे गत्वा वाक्यनिर्माण विषये काचित् चर्चा अस्माभिः करणीया। अहम् आङ्ग्लभाषया वाक्यमेकं लिखामि। प्रथमं तावत् तस्य अनुवादः भवद्भिः सर्वैः स्वस्वप्रादेशिकभाषायां करणीयः। अत्र भिन्नः ये सर्वे आगताः सन्ति ते भिन्नेभ्यः प्रदेशेभ्यः आगतवन्तः। तत्र काचन भाषा बोली तु वर्तते एव। भाषा स्यात् बोली वा स्यात्, अनुवादः तु तस्यामेव भाषायां करणीयः। अत्र बहुविधता अपेक्षिता। वाक्यं तु एकं लघुवाक्यं सुगमम्। आङ्ग्लभाषया एवं यदि लिखामि, एवं कुर्मः, किल्ड इति स्थाने लट् लकारस्य प्रयोगं कुर्मः सौकर्यार्थं। केवलं सौकर्यार्थं लट् लकारस्य प्रयोगं कुर्मः। भवतः का वर्तते प्रान्तीय भाषा? गढ़वाली भाषया यदि अहं वक्तुम् इच्छामि यद् राम किल्स रावण इति, तर्हि कथं वक्तुं शक्नुमः? रामन रावण मारि। शनैः रामन रावण मारि न हलन्ताचार्य अत्र उत्तमम्। अग्रे का वर्तते भाषा? सराजी इति बोली वर्तते। सराजी। कुत्र अस्याः भाषायाः प्रभावः कुत्र वर्तते? ओहो साधु। राम में मारा रावण, राममय उचितम। मारा केवलं सौकर्यार्थम् अत्र लिखामि। रावण सत्यम्। अस्तु, अग्रे भवतः का भाषा? कांगड़ी। राम में रावण मारा। एवमेव राम में इति रावण मार्या। अत्र क्रियापदस्य तत्र अवधानं क्रियापदं प्रति न दातव्यं। नामद्वयं यदस्ति तत्र अवधानं दातव्यम् अस्माभिः। अन्यत् किमपि
शेखावटी राजस्थानी. हाँ, राम ने तो रावण ने मार दिया. राम राम ने तो रावण ने मार दिया. राम ने रावण नो मार दिया. ओहो, रावण न मार दिया. रावण न मार दिया. अस्तु. अधुना कापि दाक्षिणात्या भाषा, कोऽपि दाक्षिणात्या वर्तते वा अत्र? कोऽपि नास्ति? गुजराती, बेंगाली, उड़िया, बंगाली. राम राम किम? रावण के मेरे किमपि किमपि मेरे छिलो एवं वा? अस्तु. उड़िया मध्ये कथं? रामो रावणो को मारे. रामो नास्ति. राम केवलं राम. रावण कु और को कु इति. रावण को मारीच. अत्र उचितम्. हिंदी भाषया कथम अस्य अनुवादः कर्तुं शक्यते? राम ने रावण को मारा. अहम महाराष्ट्रीयः अस्मि, तर्हि एकवारं मराठी भाषया अपि अनुवादं कर्तुम् इच्छामि. मराठी भाषया एवम् उच्यते, रामाने रावणाला मारले. एतावन्ति उदाहरणानि. एते सर्वे पर्यायाः पर्याप्ताः. अधुना अत्र अस्मिन् आङ्ग्लभाषायां यद् वाक्यं लिखितमस्ति तत्र परिवर्तनम् एकं करोमि. वाक्ये परिवर्तनं करोमि. वाच्य परिवर्तनं करोमि इति न वदामि. वाच्य परिवर्तनं न करोमि, केवलं वाक्ये एकं परिवर्तनं करोमि. किं परिवर्तनम्? एतयोः स्थान परिवर्तनं करोमि. राम भोपाल परिसरात् लखनौ परिसरं गमिष्यति. रावण लखनौ परिसरात् भोपाल परिसरम् आगमिष्यति इत्येव करोमि. तेन किं भवेत्? रामस्य स्थाने रावणं लिखामि, रावणस्य स्थाने रामं लिखामि. अयं तु तथा एव आगमिष्यति अत्र. अधुना युष्माभिः एतदेव परिवर्तनं भारतीय भाषासु करणीयम्. यथा रामन रावण मारे, किं भवेत्? परिवर्तितं वाक्यं. रावणं राम मारीति. मया किम् उक्तं? यद् मया आङ्ग्लभाषायां कृतं तदेव भारतीय भाषायां करणीयम् इति. मया किं कृतं तत्र? नामद्वयस्य स्थानपरिवर्तनं केवलं कृतं, तदेव करणीयम्. अयमेव अंशः अवधेयः अस्माभिः अनुवादप्रक्रियायां. करोतु भवान्. स्थानपरिवर्तनं करणीयं नामद्वयस्य. यत् अत्र कृतं तदेव यदि भारतीय भाषायां कुर्मः तर्हि रावण रामन
परम भवता तु तथा न कृतम न वा किमर्थम भवता किमुक्तम रावणं राममारि इति सत्यं किमर्थम एवं उक्तं भवता चिन्तयन्तु कर्ता राम अस्ति हा कर्ता राम अस्ति किमर्थम राम इति कर्ता इति किमर्थं वदति भवान् साक्षात् दृश्यते रामः एव रावणं मारयति दृश्यते किं यद् लिखितमस्ति तत् हा न पश्यतु भवान् अस्तु राम किल् रावण इत्यत्र कर्ता कः रावण किल् राम इत्यत्र कर्ता कः किमर्थम् सिंटैक्स इति कः शब्दारे कः संज्ञा मया न अभ्यसः प्रश्नः तु सहजः सुगमः अत्र प्रथमे वाक्ये रामः इति कर्ता किमर्थम् अपरे वाक्ये रावण कथं कर्ता अभवत् कथं कर्ता अभवत् यः नायकः आसीत् सः खलनायकः जातः खलनायकः तु नायकः जातः कस्मात् कारणात् वाक्यानाम् अनुवादे अयं वर्तते आत्मा भारतीय भाषाणां शीघ्रं परिवर्तनं तु अस्माभिः कृतः तत्र पूर्वं तु रामः आसीत् इदानीम् अस्माभिः कृतः रावणः परं किं परिवर्तनं साक्षात् कृतं वाक्य परिवर्तनं किं परिवर्तनं कृतं वाक्ये अस्तु अधुना स्पष्टीकरोमि राम किल् रावण इत्यस्य परिवर्तनम् अस्माभिः रावण किल् राम इति कृतम् अनन्तरम् अनेन भवतः नामधेयं किं धनञ्जयेन किं कृतं रामन् रावण मारि अस्य परिवर्तनं यदा करणीयमासीत् तदा तेन उक्तं रावणं रामन् मारि न वा एवमपि वक्तुं शक्यते राम रावणं मारि वक्तुं शक्यते उत न यदि रावण रामन् मारिन् इति परिवर्तनं क्रियते तर्हि आङ्ग्लभाषायां यत् नूतनं निर्मितं वाक्यमस्ति तत्र प्रान्तीयभाषायां यद् वाक्यमस्ति तत्र अनयोः भेदः भवति वा कोऽपि न कोऽपि भेदः रावण किल् राम रावण रामन् मारिन् न कोऽपि भेदः अर्थ परिवर्तनं जातं परं यदि अहम् एवं करोमि तर्हि एवं करोमि राम अत्रैव रावण अपि अत्रैव केवलं राम इति पदस्य अन्ते यत् किमपि अस्ति तस्य स्थानपरिवर्तनं करोमि चेत् अपेक्षितः परिणामः साध्यते अधुना भवद्भिः वक्तव्यं यत् अत्र किम् अवगतं युष्माभिः हिंदी में भी लिखे क्या इसको राम ने रावण को मारा हाँ ये तेन किं भवेत् सर्वे अवगन्तुं शक्नुवन्ति हाँ राम किल्ड रावण रावण किल्ड राम राम ने रावण को मारा रावण को राम ने मारा परम यदि केवलं यत् प्रातिपदिकमस्ति तस्यैव स्थानपरिवर्तनं कुर्याम तर्हि किं भवेत् रावण ने राम को उत अन्ते यदस्ति राम को रावण ने
मारा। राम किल रावण, राम ने रावण को मारा, रावण किल राम, राम को रावण ने मारा। अत्र परिवर्तित वाक्यस्य यः अर्थः अस्ति स एव अर्थः अत्रापि आगतः। केवलम् अस्माभिः किं कृतम्, अन्ते यदस्ति तस्य परिवर्तनं कृतम्। अन्ते यद् अस्ति तत् किम् अस्ति, प्रत्ययः। कीदृशः प्रत्ययः, अयमेव उच्यते विभक्ति प्रत्ययः इति। कारकस्य अभिव्यक्ति विभक्ति प्रत्ययेन भवति। किंचित् स्पष्टीकरोमि एतत्। आंग्लभाषायां प्रथमे वाक्ये राम किल रावण, अत्र राम इति कर्ता, रावण किल राम, अत्र तु रावण इति कर्ता। आंग्लभाषा पोजिशनल भाषा वर्तते, पोजिशनल भाषा, स्थाननिष्ठ भाषा वर्तते। तत्र नाम्नः यत्किमपि कार्यं विहितव्यमस्ति, क्रियते यत्किमपि कार्यं वाक्ये, कर्ता कर्म करण एतानि सर्वाणि कार्याणि वर्तन्ते। आंग्लभाषायां तस्य कार्यस्य निर्णयः निश्चिती वा स्थानेन भवति। केन भवति, नाम्नः वाक्ये स्थानं कुत्र वर्तते तेन भवति। यथा आंग्लभाषायां वाक्ये आद्यं पदं सर्वदा कर्तृरूपं स्यात्, कर्तृकारकं स्यात्। अतएव रामस्य स्थाने रावणः इति पदम् आगतं, कार्यं परिवर्तितम्। रामः रावणस्य स्थाने नीतः, तस्य कार्यं परिवर्तितम्। न वा, अवगतम् उत न? एवं आंग्लभाषा पोजिशनल लैंग्वेज इति उच्यते। परं न केवलं संस्कृत भाषा, सर्वाः एव भारतीय भाषाः न पोजिशनल भाषा, ताः तु इन्फ्लेक्शनल भाषा इति उच्यन्ते। इन्फ्लेक्शनल लैंग्वेजेस इति शब्दः आधुनिक भाषाशास्त्रे प्रयुज्यते। इन्फ्लेक्शन इति किम्, प्रत्ययलग्नाः शब्दाः, प्रत्ययेन प्रकृत्यां परिवर्तनं यत्र जायते। वाक्यानाम् अनुवाद समये अस्माभिः अवधातव्यं यत् संस्कृत भाषा अपि च सर्वाः भारतीय भाषाः इन्फ्लेक्शनल लैंग्वेजेस सन्ति। तत्र नाम्नि प्रत्ययस्य अतीव महत्वं वर्तते, स्थानस्य किमपि महत्वं न वर्तते। तत्र रूढि तु अस्ति एव, कर्ता कर्म क्रियापदम् इति, परं सा केवलं रूढि, तथा नियमः नास्ति। कथं वक्तुं शक्यते यत् संस्कृतवाक्ये अयमेव कर्ता इति? वयं कथम् अभिजानीमः यद् अयं कर्ता अस्मिन् वाक्ये इति? अद्य स्थाने यः भवति स कर्ता। हाँ, प्रथमाविभक्ति प्रत्ययः कदाचित् तत्र भवति, उत तृतीयाविभक्ति प्रत्ययः अपि वर्तते। विभक्ति प्रत्ययानाम् अतीव महत्वं वर्तते। अधुना यदा आंग्लभाषायाः संस्कृतेन अनुवादः करणीयः तर्हि का प्रक्रिया अनुसर्तव्या अस्माभिः तत् पश्यामः। अनेन एव एताम् एव संकल्पनाम् अधिकृत्य तत् पश्यामः। न केवलम् आंग्लभाषायाः अपितु प्रांतीय भाषातः अपि संस्कृतेन यदि अनुवादः करणीयः तर्हि किं किं द्रष्टव्यं, क्रमः कः भवेत् तत् पश्यामः। किमस्ति वाक्यं? राम किल्स रावण। भोः एतद् वाक्यमिति उच्यते। किमर्थम्? वाक्यमिति किम्?
अहं वाक्यपदीयस्य सन्दर्भेण न पृच्छामि, तत्र नैकाः व्याख्याः कृताः। अहं तु सामान्यां व्याख्याम् एकां पृच्छामि, यद् वाक्यमिति किं, वाक्यस्य लक्षणं किम्? एकैकेन पदोच्चयं वाक्यम् अस्तु, ध्वनिक्षेपकः लेखनी स्यूतः, पदोच्चयः वाक्यमस्ति, वाक्यमस्ति वा? पदसमूहः एव एषः, ध्वनिक्षेपकः लेखनी आकांक्षा योग्यता सन्निधिः, एते सर्वे तत्र अवधेयः अंशः सन्ति। तर्हि न केवलं पदानां समूहः इति वाक्यम्, आकांक्षा योग्यता सन्निधिः आदिभिः यस्य अन्वयं कर्तुं शक्यते, यः कमपि अर्थं सूचयति एकत्र, अयं समूहः वाक्यमिति उच्यते। तस्य के घटकाः सन्ति? तत्तु ते तु सर्वे हेतवः। वाक्ये किं किं वर्तते? प्रथमं तावत् अस्ति क्रियापदं, कदाचित् तत् अध्यारूतमपि वर्तते, न वा? भवेत् अध्यारूतम्, अध्याहारः भवेत्, परं तत्तु तत्र वर्तते एव। तर्हि क्रियापदं वर्तते। क्रियापदमिति किम्? सामान्य व्याख्या का क्रियापदस्य? गच्छति, भवति, रमते, एतानि सर्वाणि क्रियापदानि। किमर्थम्? यत् व्यापारं दर्शयति तत्पदं क्रियापदं, कार्यं दर्शयति, किमपि कार्यं क्रियां दर्शयति इति क्रियापदं। क्रियापदस्य क्रियापदेन अपेक्षते, क्रियापदस्य अपेक्षा अस्ति। यथा अस्माकम् अपेक्षा वर्तते, अहं भोजने ओदनम् इच्छामि, अपेक्षा एका, रोटिकाम् इच्छामि, शाकम् इच्छामि, दालम् इच्छामि, केचन तु मरीचिकाम् इच्छन्ति, एवं अपेक्षाः सन्ति। तथैव प्रत्येकं क्रियापदस्य एकैका अपेक्षा वर्तते। प्रायः सर्वाणि क्रियापदानि किमपेक्षन्ते? तत्र कोऽपि कर्ता स्यात्। क्रिया वर्तते, सा क्रिया करणीया केनापि, तर्हि कर्तुः अपेक्षा तु अस्ति एव सर्वत्र सर्वदा, न वा? कर्ता इति किं? स्वतन्त्रकर्ता इति न पृच्छामि। क्रियायां स्वातन्त्र्येण अवक्षितं कारकं कर्ता स्यात्, तत्सर्वं न पृच्छामि। यद् लिखितमस्ति कर्ता इत्युक्ते अस्माभिः किम् अवगम्यते? यः क्रियां करोति स कर्ता। हिंदी भाषया तु एवमपि वक्तुं शक्यते, काव्यं कर्तुं कर्ता है वो करता है, जो क्रिया करता है वो करता है इति। तर्हि कर्तुः अपेक्षा वर्तते एव। यथा अहं गच्छामि, न वा? अहम् उपविशामि। परं यदि अहं वदामि यद् अहं खादामि, तर्हि अग्रे प्रश्नः आयाति, किं खादसि इति। तर्हि खाद इति क्रियापदस्य अपेक्षा केवलं न कर्तुः वर्तते, तत्र किं खादामि इत्यस्य उत्तरमपि अपेक्षितम्। एतत् किम् इति किम्? कर्म। एवमेव भिन्नाः क्रियाः भिन्नान् भिन्नान् घटकान् अपेक्षन्ते। यथा खादामि इति स्थाने यदि अहं वदामि यच्छामि, कर्तुः अपेक्षा तु वर्तते एव। अहं यच्छामि, अग्रिमः प्रश्नः, अरे त्वं किं यच्छसि रे? अहं पुष्पमेकं यच्छामि। इतोपि प्रश्नः भवितुम् अर्हति। किं? कीदृशं तु विशेषणं वर्तते। कस्मै? अहं पुष्पमेकं यच्छामि, कस्मै यच्छामि?
एवमेव भिन्नाः घटकाः सन्ति, परन्तु प्रायः प्रत्येकं वाक्यं तत्र कर्ता कर्म क्रियापदं वर्तते। तर्हि प्रथमः क्रमे अनुवाद समये प्रथमं किम् अवगन्तव्यं ननु? सत्यं क्रियापदं। राम किल रावण इत्यत्र क्रियापदं किमस्ति? क्रियापदं प्राप्तम् अग्रिमः। क्रियापदस्य प्रथमापेक्षा एव का वर्तते? एषा क्रिया केन क्रियते, केन आचर्यते? कर्ता। एवं कुर्मः, साक्षात् कार्यं कुर्मः। अहमत्र तदेव आंग्लं वाक्यं लिखा। अस्माभिः क्रियापदं तु प्राप्तं। वध, हन, किमपि तदनन्तरं पश्यामः। हाँ, अस्य धातोः किं करणीयं तदनन्तरं पश्यामः। अत्र कर्ता कः? राम। संस्कृतेन अनुवादः यदि करणीयः तर्हि राम इति प्रातिपदिकस्य किं रूपं करणीयं? रामः। किमर्थं? विभक्ति प्रत्ययानां तत्र महत्त्वं वर्तते। एतदेव अस्माभिः साक्षात् उदाहरणेन अवगतं। राम किल रावण इत्यस्य भिन्नसु प्रान्तीयभाषासु अनुवादः कृतः अस्माभिः। रावणने, रामने, रामाने, रामै, रामे, एते सर्वे के सन्ति? तस्यां तस्यां भाषायां विद्यमानः विभक्ति प्रत्ययाः सन्ति। कर्ता यः भवति तस्य कृते प्रायः प्रथमा विभक्ति प्रत्ययः योजनीयः यदा अभिहितः स्यात् तदा पाणिनीय भाषायाम्। अस्तु, तर्हि प्रथमा कर्ता with condition applied न वा? एवमेव तत्र चिह्नं भवति सर्वदा विज्ञापनेषु। लघु चिह्नम् एकं वर्तते, दो के ऊपर एक फ्री, लघु चिह्न, कंडीशन सप्लाई। दो की कीमत 2000 से ज्यादा होनी चाहिए तदा न वा? तथैव कंडीशन सप्लाई। तर्हि अत्र लिखामि तावत् रामः इति। अग्रे राम किल्ड रावण। राम इति कर्ता, रावण इति किं? कर्म। सत्यं वा? किमर्थम्? कर्तुरीप्सिततमं कर्म, अनीप्सितम्। तत्र नैकानि सूत्राणि सन्ति, अस्माभिः पठितपूर्वाणि सर्वैः न वा? तत्सर्वं न पृच्छामि, सामान्यतया पृच्छामि। अत्र रावण इत्यत्र कर्म किमर्थम्? यः क्रियां करोति स कर्ता, कर्म इति यमुद्दिश्य क्रिया भवति। क्रियया यद् ईप्सितमस्ति मूलभूतं। किमर्थं रावणः क्रियां करोति? रामः, क्षम्यतां, किमर्थं रामः क्रियां करोति? या कापि क्रिया वर्तते सा किमर्थं? रावणस्य वधः इष्टः रावणमिति ईप्सितं, तमुद्दिश्य क्रिया भवति। यथा अहं वदामि यद् अहम् आम्रफलं खादामि, तत्र कर्म किम्? किमर्थम्? अहं किमर्थं खादामि भोः? यतोहि मह्यम् आम्रफलं रोचते न वा? एवं रावण इति कर्म। तर्हि संस्कृत भाषाया अनुवादः करणीयः अस्य वाक्यस्य। रावण इति प्रातिपदिकस्य
प्रातिपदिकेन पदनिर्माणं कथं कर्तव्यं? कः विभक्तिप्रत्ययः योजनीयः? अरे वदन्तु, सामान्यमेतत् सर्वं। वयम् अस्माभिः मन्ये अस्माभिः सर्वाणि एतत् सर्वं पठितमस्ति पूर्वमेव। केचन तु नाम अष्टाध्यायी अखिल अष्टाध्यायी कंठस्थीकृता कैश्चित् जनैः। तस्य साक्षात् उपयोजनं कथं करणीयम् अनुवादे तत् पश्यामः। तर्हि रावण इत्यत्र किं करणीयं? द्वितीया। का भवति द्वितीया? रावणम्। किमर्थं? यतोहि रावणैः कर्म। एषा कः विभक्तिप्रत्ययः? द्वितीया विभक्तिप्रत्ययः। अग्रे गच्छामः। राम किल्ड रावण। अत्रैव एक्सटेंशन कुर्मः वयं। कथं रे? कथं वदति रामः? कथं हन्ति रामः रावणं? तत्तु किमर्थं हन्ति इत्यस्य उत्तरं कथं हन्ति। तर्हि यदा क्रिया भवति तर्हि क्रियापदस्य इतोपि एका अपेक्षा वर्तते। कर्तुः अपेक्षा अस्ति, कर्मणः अपेक्षा अस्ति, परं कथं करणीया क्रिया? सत्यं। तर्हि तत्र साधनस्य अपेक्षा अस्ति। साधनं उत संज्ञा वर्तते करणं। तर्हि संस्कृतेन अनुवादसमये करणं कस्यां विभक्त्यां भवति? तृतीया विभक्त्यां भवति। तर्हि किं लेखनीयं तत्र? राम किल्ड रावण। क्षणमेकम्। अत्रैव योजयामि। विथ समथिंग, विथ एन एरो। अस्य अनुवादः कथं करणीयः? रामः सिद्धं, रावणः रावणम् इति सिद्धं। विथ एन एरो। ईशा तृतीया विभक्ति। एवमेव चतुर्थी, पंचमी, षष्ठी, सप्तमी इति क्रमः वर्तते। अनुवाद समये प्रथमम् अन्वेष्टव्यं किम्? क्रियापदम्। प्रथमं तावत् अन्वेष्टव्यं क्रियापदम्। क्रियापदस्य प्रथमा अपेक्षा का वर्तते? कर्ता। अनन्तरं तत् सर्वदा भवति एव। करणं सर्वदा भवति एव, न आवश्यकं। कदाचित् भवति, कदाचित् न भवति। अस्माभिः किं करणीयमस्ति? श्रोतभाषायां वाक्यं यथा दत्तमस्ति तत्र प्रत्येकस्य पदस्य कार्यं किमस्ति तद् अन्वेषणीयम्। अनन्तरं लक्षितभाषायां तत्कार्यं कथं साध्यते तस्य निर्णयः करणीयः। यथा हि संस्कृतेन कर्ता प्रथमा विभक्त्यां तत्र रामः इति क्रियते, परं मराठी भाषायां तु रामाने इति भवति, कुत्रचित् रामै इति भवति, कुत्रचित् रामे इति भवितुमर्हति। तद् द्रष्टव्यम्। सर्वत्र सर्वदा सर्वे विभक्ति प्रत्ययः न आयाति। यथा अग्रिमः चतुर्थी विभक्ति प्रत्ययः कुत्र भवितुमर्हति? कस्मिन् वाक्ये भवितुमर्हति? संप्रदानकारकम् इति तु संज्ञा, वयम् उपयोजनं कुर्मः। संज्ञा अस्माभिः अधीतपूर्वा, सर्वे जानन्ति, परं संप्रदानकारकं नाम
चतुर्थी विभक्ति प्रत्ययस्य उपयोजनम कस्मिन् कीदृशे वाक्ये भवितुमर्हति। यत्र किमपि प्रयोजनं भवति, प्रयोजनं तु अनन्तरम् आयाति। एषा चर्चा तु साक्षात् कारकविषयिणी चर्चा वर्तते, कारकविषयिणी चर्चा। का क्रिया तत्र भाव्या, यत्र चतुर्थी विभक्ति प्रत्ययः अपेक्षितः। क्रिया का गमगच्छति इत्यत्र, खादति इत्यत्र, लिखति इत्यत्र दान क्रिया अपेक्षिता। किं सूत्रमस्ति? कर्मणा यम अभिप्रैति संप्रदानं कीदृशं कर्म? दानस्य कर्मणा, दानेन न वा स्वत्व निवृत्ति पूर्वकं दानम् इति सर्वम् अस्माभिः पठितमस्ति, परं तस्य उपयोजनम् एवं करणीयम्। अरे अत्र अस्मिन् वाक्ये दानक्रिया दृश्यते वा? आम् सत्यम्। तर्हि तत्र न केवलं कर्ता कर्म अपि तु संप्रदानमपि अपेक्षितं। कुत्र अस्ति? कुत्र अस्ति तत्पदं यत् संप्रदानस्य कार्यं करोति? तदन्वेषणं। यथा I give a book to, तव नामधेयं किम्? ओंकार। I give a book to ओंकार इति आंग्लभाषया वाक्यं दत्तमस्ति। हिंदी भाषया वा मैंने ओंकार को किताब दी, या मैं ओंकार को पुस्तक देता हूं, एनमेव वाक्यं स्वीकुर्मः। अस्य अनुवादं कर्तुं शक्नुयामः। मैं ओंकार को पुस्तक देता हूं। प्रथमं तावत् किं द्रष्टव्यं? क्रियापदं। का अस्ति क्रिया? देता हूं। तदर्थं कस्य धातोः प्रयोगः करणीयः? दा यच्छ दा वा। अधुना किं द्रष्टव्यं? कः यच्छति? मैं इति स्थाने अहं। किं यच्छति? पुस्तकं यच्छति। अत्र मैं ओंकार को पुस्तक देता हूं, अत्र कर्म किम्? पुस्तकम् इति। किमर्थम्? तथा सहजं सुगमं नास्ति भोः। यदि पाणिनीय संकल्पना अत्र दृढा तर्हि अवगन्तुं शक्यते। किमर्थम् ओंकार इति, किमर्थं न कर्म? कर्म इति संज्ञा ओंकार इति पदेन किमर्थं न प्राप्यते? यतो हि अत्र दान कर्म वर्तते, तत्र यः स्वीकरोति सः एव संप्रदान कारक संज्ञां प्राप्नोति। तर्हि ओंकार इत्यस्य किं भवेत् संस्कृतेन? ओंकाराय। केवलम् एतत् पूरयितुम् अहमत्र ओंकाराय इति लिखामि। तस्य रामेण यत् किमपि कृतं रावणेन सह, तेन सह कोऽपि सम्बन्धः अस्य ओंकारस्य नास्ति भोः। अस्तु, अत्र सौकर्यार्थं केवलं संप्रदानम् इति लिखामि। सर्वत्र यदा दीयते तदा एव संप्रदानस्य न खलु एषः तु सामान्य परिचयः। केवलम् अग्रतो गत्वा यथा इतोपि सत्रम् एकं भविष्यति सायंकाले, तत्र अस्यैव एताः याः संज्ञाः अत्र लिखिताः सर्वाः, तेषां भिन्न भिन्नाः अर्थाः सन्ति, आयामाः सन्ति। तेषां चर्चा सायंकालीने सत्रे कुर्मः। एषः सामान्य परिचयः। संज्ञाभिः सह तु यूयं सर्वे परिचिता एव। तेषाम् उपयोजनम् अनुवाद समये कथं करणीयं तत् पश्यामः। तर्हि यद् भवति चतुर्थी विभक्ति प्रत्ययस्य विषये, तदेव भवति पंचमी विभक्ति विषये अपि। पंचमी विभक्ति प्रत्ययः सर्वत्र न आयाति, न वा? कुत्र आयाति? भवद्भिः पठितम्। अधुना उपयोजनं कुर्मः। वाक्यमेकं कथयतु, आंग्लभाषया हिंदी भाषया वा, यत्र पंचमी विभक्ति प्रत्ययस्य प्रयोगः आवश्यकः एव। गंगा हिमालय से बहती है। इतोपि राम घर से विद्यालय जाता है। राम घर से विद्यालय जाता है। अस्य अनुवादं कर्तुं शक्यते वा? राम घर से विद्यालय जाता है। अस्य अनुवादं कुरु।
क्रमस्यानुसर्तव्यः व्यवस्थितं गच्छति न वा प्रथमं तावत् किं द्रष्टव्यं का अस्ति क्रिया कः गच्छति अतः रामः इति वक्तव्यं रामः यत्र गच्छति तत् किं भवति कर्मसंज्ञा प्राप्यते एतत् अनन्तरं पश्यामः किञ्चित् सूक्ष्ममस्ति यदि न अवगम्यते तर्हि चिन्ता मास्तु केवलम् अत्र एवमेव अवधेयं यत् यत्र वयं गच्छामः यत्र कोऽपि गच्छति तत् तत्र द्वितीयाविभक्तेः प्रत्ययः आगच्छति कुत्र गच्छति सा विद्यालयस्य किं भवेत् विद्यालयं भवेत् अधुना किम् अवशिष्टमस्ति राम घर से है ना ऐसा ही कुछ था ना आपने क्या कहा राम घर से विद्यालय को जाता है हाँ विद्यालय को जाता है ये परिवर्तन अधुना कृतं वा तदेव मया उक्तं तदेव यह मया उक्तं यत् एतत् अतीव महत्वपूर्णमस्ति यह मया उक्तं यत् प्रांतीय भाषातः संस्कृत भाषया यदा अनुवादः करणीयः तदा सूक्ष्मतया द्रष्टव्यं ननु केचन अंशाः सूक्ष्मतया द्रष्टव्याः किं किं सामान्यतः तु संस्कृतस्य व्याकरणं प्रांतीय भाषाणां व्याकरणं तु समानमेव इति वयं चिन्तयामः परं तथा नास्ति महोदयेन प्रथममेव उक्तं यत् राम घर से विद्यालय जाता है तत्र दोषः अस्ति इति अहं न वदामि संस्कृत व्याकरणस्य दृष्ट्या यदि पश्यामः तर्हि दोषः अस्ति परं ये जयपुरे ये सर्वे सामान्य जनाः हिंदी भाषया व्यवहरन्ति तैः पाणिनी पठितः वा अष्टाध्यायी पठिता वा ते जानन्ति वा यत् गत्यर्थकमस्ति एतत् यत्र गम्यते तत्र द्वितीया विभक्ति प्रत्ययः करणीयः इति एतत् सर्वं ते जानन्ति वा ते न जानन्ति अतः ते वदन्ति राम घर से विद्यालय जाता है एवमेव प्रयोगः लेखने अपि दृश्यते परम् अस्माभिः संस्कृतेन अनुवादसमये किं द्रष्टव्यं पाणिनीय व्याकरणस्य दृष्ट्या अनुवादः कथं कर्तव्यः तद् द्रष्टव्यं भवेत् कदाचित् हिंदी भाषया लिखितं यत् राम घर से विद्यालय जाता है परम अस्माभिः अवगन्तव्यं यदत्र घर विद्यालय इति स्थाने विद्यालय को इति प्रयोगः अपेक्षितः तर्हि तादृशमेव परिवर्तनं संस्कृतेन एव कर्तुम् आवश्यकं तर्हि कुर्मः तावत् रामः विद्यालयं गच्छति घर से इति किं किमर्थं भोः अपादानम् ओह परं किमस्ति एतत् अपादानं सूत्रं न इच्छामि अहं जानामि सूत्रं तु सर्वे एवं वक्तुं शक्नुवन्ति अपादानम् इति किम् अहं किञ्चित् दृश्यमाध्यमेन यतोहि अहं नाटकादिषु रतः सर्वदा तत्र दृक्श्राव्यमाध्यमस्य प्राधान्यं वर्तते दृश्यमाध्यमेन किञ्चित् दर्शयामि तेन सह ब अपि कक्षायां सर्वदा भवति परं तस्मिन् दिने किं जातं भ्रमणध्वनि यन्त्रं नुदितं मधुरध्वनि आगतः कस्यापि अतः ब इतः निर्गतः एषा कक्षा ब इतः निर्गतः अत्र च प्राप्तः काव्ये वदन्ति यत् वियोगः जातः इति कस्मात् वियोगः जातः न अ इति मनुष्य कक्षायाः वियोगः जातः इति वक्तव्यं यत्र वियोगः वर्तते तत्र तत्र पंचमी विभक्ति प्रत्ययः अपेक्षितः यतोहि तत्र अपादानकारकं भवति
अधुना कथयत सूत्रं किमस्ति। ध्रुवम् अपाये, अपायः विश्लेषः, अपाये यद् ध्रुवं चलं वा यदि वा चलं सर्वं पठितमस्ति। यत्र यत्र वियोगः अपेक्षितः साक्षात् वा अध्यारुतः वा, एवं न यत् सर्वदा वियोग दर्शकं पदं क्रियापदम् आयाति एव वाक्ये, कदाचित् सूच्यते अपि वियोगः, तत्र अपादानकारकं किं, पंचमविभक्ति प्रत्ययः कस्य नाम्नः कृते करणीयः। पंचमी विभक्ति प्रत्ययः कुत्र प्रयोक्तव्यः, एतत् एषः तु निर्णयः जातः यत् यत्र वियोगः अस्ति, वियोग क्रिया वर्तते, तत्र पंचमी विभक्ति प्रत्ययः आयाति। कुत्र? कर्तुः, कर्तुः स्थाने, कर्मस्थाने, करणस्थाने। तर्हि अरे अपादानमिति किं तदेव पृच्छामि। यस्मात् वियोगस्य यत् स्थानं वर्तते, वियोगस्य यत् स्थानं वर्तते, कदाचित् तत् स्थानं स्थिरं यथा कक्षा। ब ओंकारः अत्र उपविष्टः, एषा कक्षा, ओंकारः बहिर्गतः, वियोगः जातः, तत्र कक्षा अत्र एव आसीत्, अत्र एव वर्तते, ओंकारः तु बहिर्गतः, अतः कक्षा पंचमी विभक्त्या। परं सर्वदा एव यत् स्थानम् अस्ति तत् स्थिरं भवेत् इति न। यथा यथा देवदत्तः धावतः अश्वात् पतितः, उत आम्रफलं वृक्षात् पतितं, वृक्षः स्थिरः एव इति न अपेक्षितम्। शाखा या तस्या वर्तते, दोलायमाना यदि अस्ति तर्हि किम् अपादानकारकं न करणीयम्? करणीयमेव। अत एव वियोगस्य स्थानं वर्तते तत्र पंचम विभक्ति प्रत्ययः करणीयः, यतो हि तदेव अपादानम् इति वयं सर्वे जानीमः। एतत् स्पष्टं वा? अन्वेषणीयं क्रिया इति का, तस्य अपेक्षितः अर्थः का, अनन्तरं तत्र पंचमी विभक्ति कारकम् अपेक्षितं वा तद् द्रष्टव्यम्। दिखामि केवलम् अत्र केवलम् उदाहरणार्थं वाक्यमेकं कुर्मः। किमासीत् तद् वाक्यं? राम घर से विद्यालय को गया इति एव आसीत् न? घर से इत्यस्य किं भवितुमर्हति? गृहात्। अधुना किञ्चित् क्रमपरिवर्तनं कुर्मः। सप्तमी विभक्त्याः एव प्रयोगः, सप्तमी विभक्ति प्रत्ययस्य प्रयोगः कुत्र भवितुमर्हति तत् पश्यामः। कथयन्तु किल, वयं सर्वे जानीतः। सप्तमी विभक्ति प्रत्ययः कुत्र आयाति? आधारे। आधारे इति किम्? सप्तमी अधिकरणम्, आधारोधिकरणम्, आधारः त्रिधः, औपश्लेषिकः, वैषयिकः, सर्वं मयापि किञ्चिदेव पठितमस्ति, परं तत् सर्वं स्मरामि। अहं पृच्छामि यत् यदि आङ्ग्लवाक्यं दत्तमस्ति तर्हि तत्र अरे यत्र तु सप्तमी विभक्ति प्रत्ययः करणीयः इति कथम् अवगन्तव्यम्? यस्मिन् विषयः। अस्तु, एक्सटेंशन करोमि, अस्यैव वाक्यस्य एक्सटेंशन करोमि। Ram killed Ravan with an arrow in war. श्रीलंकायां कुत्र बहूनि स्थानानि वर्तन्ते। इतोपि एक्सटेंशन करोमि। दीर्घं वाक्यमेकम्। अस्य अनुवादः करणीयः। Ram killed Ravan with an arrow in the battlefield in the evening. Ramah siddham, Ravanam
सिद्धम विथ एन एरो तस्य किं भवेत् बाणेन सिद्धम इन द बैटलफील्ड प्रथमं तावत् शब्दचयनं करणीयं बैटलफील्ड इत्यस्य कृते तथा तु नैके शब्दाः सन्ति रणभूमिः युद्धभूमिः वयम् एवं कुर्मः अकारान्तं पदं चिनुमः सरल सरलमानकं संस्कृतं तस्य तत्त्वमेकम् अस्ति पठितम् अस्माभिः सर्वे युद्धक्षेत्र रणाङ्गणं रणाङ्गणं रणाङ्गणम् इत्यस्य किं भवेत् संस्कृते रणाङ्गणे किमर्थं यतोहि तत् स्थानमस्ति क्रियायाः आधारः इति किम् आधारस्य स्वरूपं सामान्यतया द्विविधं वर्तते स्थानं समयः किं तत् स्थानं वा समयः वा तर्हि स्थानमस्ति अतः सप्तमी विभक्त्या किं लेखनीयम् अत्र रणाङ्गणे इति in the battlefield siddham in the evening किं सूचयति क्रियायाः कालं सूचयति अतः सप्तमी विभक्त्यामपि आधारः तर्हि सायंकाले अस्तु अस्य किमपि स्पष्टीकरणं मया न दत्तमस्ति किमर्थं सम्प्रदानम् अपादानम् इति किम् अधि ओ तर्हि एतासां संज्ञानां स्पष्टीकरणं मया न कृतं यतोहि एतत् सर्वं युष्माभिः ज्ञातपूर्वम् इति तस्य एकम् उत्तरम् अन्यत् उत्तरम् अस्ति यत् एतासां संज्ञानां स्पष्टीकरणम् अनन्तरम् अपि भवितुम् अर्हति अस्तु अधुना किम् अवशिष्टम् षष्ठी विभक्ति तत्पूर्वं प्रश्नमेकं पृच्छामि Ram killed Ravan with an arrow in the battlefield in the evening. अत्र क्रिया का किल अन्यानि यानि पदानि सन्ति तेषां क्रियया सह कोऽपि सम्बन्धः वर्तते कः सम्बन्धः साक्षात् सम्बन्धः वर्तते क्रियया सह साक्षात् सम्बन्धः वर्तते सम्बन्धः वर्तते तान् विना क्रिया भवितुमेव न अर्हति यदि रामः न स्यात् कर्ता यदि रावणः न स्यात् यदि बाण न भवेत् एवमेव एते सर्वे घटकाः क्रियया सह क्रियापदेन सह वा साक्षात् संबद्धः तान् विना क्रिया भवितुम् अतएव तानि सर्वाणि कारकम् इति किम् कारकम् इति संज्ञायाः लक्षणं किम् क्रियाम् अन्वेति अन्वेति नाम क्रियया सह अन्वयः भवति येन पदस्य इति नाम्नः प्रातिपदिकस्य अन्वयः क्रियया सह येन भवति तत्कारकम् तस्य कारकस्य अभिव्यक्ति विभक्ति प्रत्ययेन भवति एतद् अवगतं वा कारकं तु किमपि अव्यक्तमस्ति
कर्ता कर्म एतत् सर्वं लिखितमस्ति वा? तत्तु अव्यक्तमस्ति, तस्य अभिव्यक्ति विभक्ति प्रत्ययेन भवति। सु इत्यादयः सर्वे एतत् स्पष्टम्। अधुना अहम् अस्मिन्नेव वाक्ये अन्ततः इतोपि एकम् एक्स्टेन्शन् करोमि, तस्य अनुवादः करणीयः। कर्तुं शक्यते? अधुना तु सर्वं स्पष्टमस्ति। तर्हि एक्स्टेन्शन् एवमस्ति, Dasharatha's son Ram killed Ravan with an arrow in the battlefield in the evening. दशरथस्य पुत्रः मया ज्ञातमस्ति यत् दशरथः सन् इत्यस्य अनुवादः तु सुगमः। प्रश्नः तु साक्षात् अयं नास्ति। प्रश्नः एवमस्ति यत् अत्र दशरथस्य इति किं कारकम्? दशरथस्य इति किं कारकम्? सम्बन्धकारकम् इति वक्तव्यम्। हाँ, कारकमेव। किमर्थम्? क्रियया सह साक्षात् कोऽपि सम्बन्धः तत्र नास्ति, परम् अन्येन पदेन सह सम्बन्धः वर्तते। अनुवादसमये एतत् द्रष्टव्यं न। प्रथमं तावत् तानि सर्वाणि पदानि अन्वेष्टव्यानि यत्र कारक विभक्तेः प्रयोगः अपेक्षितः। अनन्तरं यत्किमपि अवशिष्टमस्ति तत्र कारक विभक्ति योजनीया उत न तद्द्रष्टव्यम्। यदि तस्य निर्णयं कर्तुं न शक्यते तर्हि कस्याः विभक्तेः प्रयोगः करणीयः? शेषे अवगतम्? सर्वदा सर्वत्र विभक्ति प्रत्ययः कारकम् एव सूचयति इति न। यथा नमः सभायै, सभायै इत्यत्र का विभक्ति का किं कारकम्? चतुर्थी कारकम्। किमर्थं भोः? कारकं वा एतत्? अस्य अधिकम् अध्ययनं वयम् अग्रिमे सत्रे कुर्मः। सर्वदा सर्वत्र विभक्ति प्रत्ययः कारकमेव सूचयति इति न, परं यत्र यत्र कारक प्रयोगः अपेक्षितः सः प्रथमं तावत् द्रष्टव्यः। तर्हि अनुवादे प्रथमं किं द्रष्टव्यं? क्रिया द्रष्टव्या। अनन्तरं अनया क्रियया किं किम् अपेक्षितमस्ति तत्सर्वम् अन्वेषणीयं। तत्र यः विभक्ति प्रत्ययः उपयोजनीयः तस्य योजना करणीया। यदवशिष्यते तत्र यदि कारक विभक्तेः प्रयोगः न अपेक्षितः तर्हि षष्ठी विभक्तेः प्रयोगः करणीयः। एवं सुगमतया सरलः मानकः च अनुवादः अस्माभिः कर्तुं शक्यते। कथं? यत्किमपि कारक प्रकरणे अस्माभिः अधीतम् अस्ति तस्य सम्यक् उपयोजनं कुर्मः चेत्। अवगतं सर्वम्? अस्तु, तर्हि अयमेव आसीत् तर्हि अवधेयः अंशः। अहं चिन्तयामि यद् यदि एतत् सत्रं भवतां कृते विशेषतः अनुवादस्य कृते उपयुक्तं भवेत् तर्हि सुफलं भवेत् इति उक्त्वा विरमामि। धन्यवादः। एकः प्रश्नः वर्तते, भवतां नागच्छति अहमेव पृच्छामि। रामः ग्रामं गच्छति उत रामः ग्रामाय गच्छति? प्रथमं शुद्धं, द्वितीयं शुद्धं, उभयं सिद्धं, उभयं अशुद्धं?
प्रथमं शुद्धं द्वितीयं ग्रामाय गच्छति इति न तथा शुद्धम केनापि उक्तं शुद्धमिति किमर्थं किमर्थं कथं भोः वदतु एकवारं व्याख्यानं करोतु वदतु सर्वेषां